अथैकाधिकशततमः सर्गः। शक्त्या निपातितम् दृष्ट्वा रावणेन बलीयसा लक्ष्मणम् समरे शूरम् शोणितौघपरिप्लुतम् स दत्त्वा तुमुलम् युद्धम् रावणस्य दुरात्मनः विसृजन्नेव बाणौघान् सुषेणमिदमब्रवीत् एष रावणवीर्येण लक्ष्मणः पतितो भुवि सर्पवच्चेष्टते वीरो मम शोकमुदीरयन् शोणितार्द्रमिमम् वीरम् प्राणैः प्रियतरम् मम पश्यतो मम का शक्तिर्योद्धुम् पर्याकुलात्मनः अयम् स समरश्लाघी भ्राता मे शुभलक्षणः यदि पञ्चत्वमापन्नः प्राणैर्मे किम् सुखेन वा लज्जतीव हि मे वीर्यम् भ्रश्यतीव कराद्धनुः सायकाव्यवसीदन्ति दृष्टिर्बाष्पवशम् गता अवसीदन्ति गात्राणि स्वप्नयाने नृणामिव चिन्ता मे वर्धते तीव्रा मुमूर्षापि च जायते भ्रातरम् निहतम् दृष्ट्वा रावणेन दुरात्मना निष्टनन्तम् तु दुःखार्तम् मर्मण्यभिहतम् भृशम् राघवो भ्रातरम् दृष्ट्वा प्रियम् प्राणम् बहिश्चरम् दुःखेन महताविष्टो ध्यानशोकपरायणः परम् विषादमापन्नो विललापाकुलेन्द्रियः भ्रातरम् निहतम् दृष्ट्वा लक्ष्मणम् रणपांसुषु विजयोऽपि हि मे शूरनप्रियायोपकल्पते अचक्षुर्विषयश्चन्द्रः काम् प्रीतिम् जनयिष्यति किम् मे युद्धेन किम् प्राणैर्युद्धकार्यम् न विद्यते यत्रायम् निहतः शेते रणमूर्धनि लक्ष्मणः यथैव माम् वनम् यान्तमनुयाति महाद्युतिः अहमप्यनुयास्यामि तथैवैनम् यमक्षयम् इष्टबन्धुजनो नित्यम् माम् स नित्यमनुव्रतः इमामवस्थाम् गमितो राक्षसैः कूटयोधिभिः देशे देशे कलत्राणि देशे देशे च बान्धवाः तन्तु देशम् न पश्यामि यत्र भ्राता सहोदरः किम् नु राज्येन दुर्धर्ष लक्ष्मणेन विना मम कथम् वक्ष्याम्यहम् त्वम् वाम् सुमित्राम् पुत्रवत्सलाम् उपालम्भम् न शक्ष्यामि सोढुम् दत्तम् सुमित्रया किम् नु वक्ष्यामि कौसल्याम् मातरम् किम् नु कैकयीम् भरतम् किम् नु वक्ष्यामि शत्रुघ्नम् च महाबलम् सह तेन वनम् यातो विना तेनागतः कथम् इहैव मरणम् श्रेयो न तु बन्धुविगर्हणम् किम् मया दुष्कृतम् कर्म कृतमन्यत्र जन्मनि येन मे धार्मिको भ्राता निहतश्चाग्रतस्थितः हा भ्रातर्मनुजः श्रेष्ठशूराणाम् प्रवर प्रभो एकाकी किम् न माम् त्यक्त्वा परलोकाय गच्छसि विलपन्तम् च माम् भ्रातः किमर्थम् नावभाषसे उत्तिष्ठ पश्य किम् शेषे दीनम् माम् पश्य चक्षुषा शोकार्तस्य प्रमत्तस्य पर्वतेषु वनेषु च विषण्णस्य महाबाहो समाश्वासयिता मम राममेवम् ब्रुवाणम् तु शोकव्याकुलितेन्द्रियम् आश्वासयन्नुवाचेदम् सुषेणः परमम् वचः त्यजे माम् नरशार्दूलबुद्धिम् वैक्लव्यकारिणीम् शोकसञ्जननीम् चिन्ताम् तुल्याम् बाणैश्च मुमुखे नैव पञ्चत्वमापन्नो लक्ष्मणो लक्ष्मिवर्धनः न ह्यस्य विकृतम् वक्त्रम् न च श्यामत्वमागतम् सुप्रभम् च प्रसन्नम् च मुखमस्य निरीक्ष्यता पद्मपत्रतलौ हस्तौ सुप्रसन्ने च लोचने नेदृशम् दृश्यते रूपम् गतासूनाम् विशाम्पते विषादम् मा कृथा वीरसप्राणोऽयमरिन्दमा आख्यातितु प्रसुप्तस्य स्रस्तगात्रस्य भूतले सोच्छ्वासम् हृदयम् वीरकम्पमानम् मुहुर्मुहुः एवमुक्त्वा महाप्राज्ञः सुषेणो राघवम् वचः समीपस्थमुवाचेदम् हनूमन्तम् महाकपिम् सौम्य शीघ्रमितो गत्वा पर्वतम् हि महोदयम् पूर्वम् तु कथितो योऽसौ वीरजाम्बवता तव दक्षिणे शिखरे जाताम् महौषधिमिहानया विशल्यकरणीम् नाम्ना सावर्ण्यकरणीम् तथा
सञ्जीवकरणीम् वीरसन्धानीम् च महौषधीम् सञ्जीवनार्थम् वीरस्य लक्ष्मणस्य त्वमानय इत्येवमुक्तो हनुमान् गत्वा चौषधिपर्वतम् चिन्तामभ्यगमच्छ्रीमानजानंस्तामहौषधीः तस्य बुद्धिः समुत्पन्ना मारुतेरमितौजसः इदमेव गमिष्यामि गृहीत्वा शिखरम् गिरेः अस्मिंस्तु शिखरे जातामोषधीम् ताम् सुखावहाम् प्रतर्केणावगच्छामि सुषेणो ह्येवमब्रवीत् अगृह्य यदि गच्छामि विशल्यकरणीमहम् कालात्ययेन दोषः स्याद्वैक्लव्यम् च महद्भवेत् इति सञ्चिन्त्य हनुमान् गत्वा क्षिप्रम् महाबलः आसाद्य पर्वतश्रेष्ठम् त्रिः प्रकम्प्य गिरेः शिरः फुल्लनानातरुगणम् समुत्पाट्य महाबलः गृहीत्वा हरिशार्दूलो हस्ताभ्याम् समतोलयत् सनीलमिव जीमूतम् तोयपूर्णम् नभस्थलात् उत्पपात गृहीत्वा तु हनूमान् शिखरम् गिरेः समागम्य महावेगः सन्न्यस्य शिखरम् गिरेः विश्रम्य किञ्चिद्धनुमान् सुषेणमिदमब्रवीत् औषधीर्नावगच्छामि ता अहम् हरिपुङ्गव तदिदम् शिखरम् कृत्स्नम् गिरेस्तस्याहृतम् मया एवम् कथयमानम् तु प्रशस्य पवनात्मजम् सुषेणो वानरः श्रेष्ठो जग्राहोत्पाट्य चौषधीः विस्मितास्तु बभूवुस्ते सर्वे वानरपुङ्गवाः दृष्ट्वा तु हनुमत्कर्म सुरैरपि सुदुष्करम् ततः संक्षोदयित्वा तामोषधीम् वानरोत्तमः लक्ष्मणस्य ददौ नस्तः सुषेणः सुमहाद्युतिः सशल्यः समाघ्राय लक्ष्मणः परवीरः विशल्यो विरुजः शीघ्रमुदतिष्ठन्महीतलात् तमुत्थितम् तु हरयो भूतलात् प्रेक्ष्य लक्ष्मणम् साधु साध्विति सुप्रीता लक्ष्मणम् प्रत्यपूजयन् ह्येहीत्यब्रवीद्रामो लक्ष्मणम् परवीरः सस्वजे गाढमालिङ्ग्य बाष्पपर्याकुलेक्षणः अब्रवीच्च परिष्वज्य सौमित्रिम् राघवस्तदा दिष्ट्या त्वाम् वीर पश्यामि मरणात् पुनरागतम् न हि मे जीवितेनार्थः सीतया च जयेन वा को हि मे जीवितेनार्थस्त्वयि पञ्चत्वमागते इत्येवम् ब्रुवतस्तस्य राघवस्य महात्मनः खिन्नः शिथिलया वाचा लक्ष्मणो वाक्यमब्रवीत् ताम् प्रतिज्ञाम् प्रतिज्ञाय पुरा सत्यपराक्रमा लघुः कश्चिदिवा सत्त्वो नैवम् त्वम् वक्तुमर्हसि न हि प्रतिज्ञाम् कुर्वन्ति वितथाम् सत्यवादिनः लक्षणम् हि महत्त्वस्य प्रतिज्ञापरिपालनम् नैराश्यमुपगन्तुम् च नालन्ते मत्कृते नघा वधेन रावणस्याद्य प्रतिज्ञामनुपालय न जीवन् यास्यते शत्रुस्तव बाणपथम् गतः नर्दतस्तीक्ष्णदंष्ट्रस्य सिंहस्येव महागजः अहम् तु वधमिच्छामि शीघ्रमस्य दुरात्मनः यावदस्तन्न यात्येष कृतकर्मादिवाकरः यदि वधमिच्छसि रावणस्य सङ्ख्ये यदि च कृताम् हि तवेच्छसि प्रतिज्ञाम् यदि तव राजसुताभिलाष आर्य कुरु च वचो मम शीघ्रमद्य वीरा इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 1,000तमः सर्गः।